अय्यप्पस्वामी अष्टोत्तरशतनामस्तोत्रम् महाशास्ता महादेवो महा व्ययः लोककर्ता लोकभर्ता लोकहर्ता परात्परः त्रिलोकरक्षको धन्वी भूतसैनिकः मन्त्रवेदी महावेदी मारुतो जगदीश्वरः लोकाध्यक्षोऽग्रणिः श्रीमानप्रमेयपराक्रमः सिंहरूढो गजारूढो हयारूढो महेश्वरः नानाशास्त्रधरो नर्गो नानाविद्याविशारदः नानारूपधरो वीरो नानाप्राणिनिषेवितः भूतेशो भूतितो भृत्यो भुजङ्घाभरणोज्वलः पुष्पबाणो महरूपो महप्रभुः या देवि सुतो मान्यो महनीयो महागुणः महशैवो महरुद्रो वैष्णवो विष्णुपूजकः विघ्नेशो वीरभद्रीशो भैरवो षण्मुखप्रियः मेरुशृङ्गसमासीनो मुनिसङ्गनिषेवितः देवो भद्रो जगन्नाथो गणनाथो गणेश्वरः महायोगी महामायी महा महस्तिरः, देवशास्ता भूतशास्ता भीमः स पराक्रमः नागहरो नागकेशो व्योमकेशः सनातनः सगुणो निर्गुणो नित्यो नित्यतृप्तो निराश्रयः लोकाश्रयो गुणाधीशश्चतुष्टिः कलामयः ऋग्याजुःसामतैर्वात्मा मल्लकासुरभञ्जनः त्रिमूर्तिदैत्यमतनः प्रकृतिः पुरुषोत्तमः कालज्ञानी महज्ञानी कामदः कमलेक्षणः कल्पवृक्षो महावृक्षो विद्यावृक्षो विभूतिदः संसारतापविच्छेता पशुलोकाभयङ्करः रोगहन्ता प्राणदाता परगर्वा विभञ्जनः सर्वशास्त्रात्तो नीतिमान् पापभञ्जनः पुष्कलापूर्णसंयुक्तः परमात्मा सतां गतिः अनन्तादित्यशङ्काशः सुब्रह्मण्यानुजो बली भक्तानुकम्पी देवेशो भगवान् भक्तवत्सलः ना वीडियो का न लैक्ति षेर् चि सब्स्क्रैब्दी